जदन्नेन्नातिरोहति एतावानस्य महिमातो जायाशपुरुखः पादोश विश्वाभूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध्व उदेत्पुरुखः पादोष्येय भवदभुवनः ततो व्यखवं विग्रामसासनन्नवने अभि ततो विराडजायत विराजो अधिपुरुखः स्वजातो अत्यर्चता पश्चात् भूमिवतो पुरा तस्मादज्ञा सर्वहुतः समृद्धं मृगदाजम् वसुस्तांशग्रे वायव्या नाराण्या ग्राम्यांशजे तस्मादज्ञा सर्वहुता ऋचः सामानि जगिरे छन्दगुंसि जगिरे तस्मादजायत तस्मादस्वा अजायन्त जेके चोभया दतः गावोह जगिरे तस्माज्जाता अजावयः तं दज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋगयश्चे यत्पुरुखं व्यदधुः कथिदां व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरु पादौशैते ब्राह्मणोष मुखमासीत् बाहुराजन्यः कृतः उरुतवैश्यपदव्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जाता चक्षुः सूर्यो अजायत श्रोत्राद्वायुष्यप्राणश्च मुखा दग्निरजायत नाभ्या आसीदन्तरिक्षगुंशेष्णोर्द्यौः समवर्तत पदव्याम्बो मृदिसः श्रोत्रादथ लोकां मगल्पयन् यत्पुरुखेण हविका देवा यद्यमतन्वत वसन्तोषासिदागं ग्रीक्म इदमः सारद्यभिः सप्तास्यासन्वैदश्रीः सप्तसमिदः कृतः देवा जदग्धन्धन्वान अवदन् पुरुखं असुम्म यदनेन यद्यमयजन्ददे वास्तानि धर्माणि व्रतमान्याधन्न ते अनागं महिमानः सचन्द यत्र पूरवे साध्या सन्ति देवाः अदभ्यः संभृतः पृथिव्ये रसाच विश्वकर्मणः समावर्तताग्रे तस्य त्वष्टा वेदधद्रूपमेचितन्मर्तस्य माज्जान्नमग्रे वेदाहमेतं पुरुखं महान्तमदित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः अन्धा विद्यते यणाय प्रजापतिशरति गर्भे अन्दरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरासस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः आसपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रितब्रुवन्न यस्वैवं ब्राह्मणो विद्यादस्य देवा असन्वसे श्रीशते लक्ष्मीशते पदकन्यावहोरात्रे पासर्वे नक्षत्राणि रूपमस्मिनो व्याधम्म इसरण्यखाणा मुम्मैखाण सर्वलोकमैखाणा